संस्कृतम् अस्माकम् आयुर्वेदस्य भाषा अस्ति। किं संस्कृतस्य विना आयुर्वेदं न पठितुं शक्नोति? पठितुं शक्नोति, परन्तु संहितायां सम्यक् ज्ञानं न ज्ञास्यामि। कथम्? अस्माकं पाठ्यक्रमे संस्कृतविषयाध्ययनम् अनिवार्यमस्ति, एवम् अस्माकम् आयुर्वेदस्य सर्वे संहितामपि संस्कृतमेव भवन्ति। एवम्। आम्, एकः प्रश्नमस्ति। किम्? आङ्ग्लभाषायाः त्रिदोषानि नाम किम्? वाता, पित्ता, कफः। अरे, एषा अपि संस्कृतमस्ति, आङ्ग्लभाषा नास्ति। आम्, आङ्ग्लभाषायां त्रिदोषं नास्ति। नास्ति, अतः संस्कृतम् अतीव आवश्यकमस्ति। परन्तु संस्कृत कठिनमस्ति। एषा अतीव सरला भाषा अस्ति। सरला? कथम्? इदानीं वद, सप्तधात्वा नामानि किम्? रस, रक्त, मेद। किं भवेत्? क्रमानुसारेण वद। क्रमानुसारेण? आम्, अहं वदामि। रक्ताशुक्लमांसयोः अस्थिमज्जासूत्राणि धात्वा सप्तदश्याम्। श्लोकरूपं सम्यक् अस्ति। अस्तु, इदानीं वद, त्रिदोषाणां प्रभावसमये किम्? प्रातःकाले कफ, मध्याह्नकाले पित्त, रात्रिकाले वात, बाल्यावस्था कफ, युवावस्था पित्त, वृद्धावस्था वात। भोजनान्तरे किम्? तत् न जानामि। अहं वदामि। वयोअहोरात्रिभुक्तानां ते मध्याधिकक्रमात्। एषः अतीव सरला अस्ति। संस्कृत अतीव सरला अस्ति। इदानीम् अहमपि संस्कृतं पठामि। केवलं त्वमेव न, अद्य वयं सर्वे संस्कृतं वदामः, संस्कृतम् एव पठामः। धन्यवादः। नमामि नमो नमस्चारु। Where are you going, Vaishnavi? अहं संस्कृत संभाष्य महाविद्यालयं गच्छामि। Are you going there to learn Sanskrit? आम्, अहं संस्कृत गन्तुं, पठितुम्, अवगन्तुं गच्छामि। Okay, I understand, but what is Sanskrit? Can you tell me? आम्, संस्कृत अस्माकं भाषा अस्ति। संस्कृत अस्माकं गौरवस्य अस्ति। संस्कृत अस्माकं संस्कृतिः अस्ति। So you want to become a priest or pandit? नैव, अहं वैद्यः भविष्यामि। अहं जनानां चिकित्सा करिष्यामि। न तु जनानाम् अपि तु जीवानि। Do you still think patients can be treated by reciting shloks? आम्, आयुर्वेदस्य मन्त्राणां चिकित्सा अपि वर्तते। मन्त्राणाम् आवश्यकं संस्कृतं वर्तते। संस्कृतम् अति आवश्यकम्। Today, English is internet language. We can communicate to people globally. Can you still think Sanskrit can be a language to communicate? आम चारु, संस्कृत अस्माकं भाषा अस्ति। संस्कृत वात, पित्त, कफ इति त्रयोदोषः अस्ति, परन्तु ते आङ्ग्लभाषया कर्तुं न शक्नोति। वातदोष एव नास्ति, पित्तदोष वायु नास्ति, कफदोष कृतं नास्ति। तेषां स्वास्थ्यकारकः त्रयोदोषः अति आवश्यकः वर्तते। Please tell me some more uses of Sanskrit. संस्कृत अस्माकं गौरवम् अस्ति। संस्कृत प्राचीनकालतम भाषा अस्ति। संस्कृत अनेकानां भाषाणां जननी अस्ति। संस्कृत अस्माकं संस्कृतिः अस्ति। Even I know English too. Do you understand what is the importance of Sanskrit? Is there any other query related to Sanskrit? मया अवगतं संस्कृत सम्भाषणं कृत्वा भविष्यामि। 10 दिवसे शिबिरे कृत्वा संस्कृत गच्छामि। So we are concluding our sentence. We are concluding our discussion that it is necessary to learn Sanskrit. It is necessary to teach Sanskrit. It is necessary to understand Sanskrit. In Ayurveda, Sanskrit is a very important. Even shloka are in Sanskrit. So we are then concerned to related to Sanskrit. And इस संभाषण के माध्यम से हम यह कहना चाहते हैं कि संस्कृत केवल एक भाषा नहीं, बल्कि भारतीय संस्कृति, विज्ञान
सादरं नमः। अस्माकं भारतदेशस्य विभिन्नानां राज्यानां संस्कृतिं प्रदर्शयितुम् अहम् एकं गीतं प्रस्तौमि। यानि तु सन्ति राजस्थानजनाः, यानि तु सन्ति राजस्थानजनाः, मोटरियानि खम्माघणि भवति, मोटरियानि रिद्धयं सन्नन सन्नन भवति। यानि तु सन्ति पंजाब जनाः, यानि तु सन्ति पंजाब जनाः, मोटरियानि बल्ले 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 भवति, मोटरियानि हृदयं सन्नन सन्नन भवति। यानि तु सन्ति महाराष्ट्र जनाः, यानि तु सन्ति महाराष्ट्र जनाः, मोटरियानि स्वादुमोदकं भवति, मोटरियानि हृदयं सन्नन सन्नन भवति। यानि तु सन्ति गुजरात जनाः, यानि तु सन्ति गुजरात जनाः, मोटरियानि केम छो भवति, मोटरियानि हृदयं सन्नन सन्नन भवति। यानि तु सन्ति बंगाल जनाः, यानि तु सन्ति बंगाल जनाः, मोटरियानि रसगुल्लो भवति, मोटरियानि हृदयं सन्नन सन्नन भवति, मोटरियानि हृदयं सन्नन सन्नन भवति। ओंकारस्य उच्चारणमपि कर्तव्यं तारस्वरेण तदनन्तरम् अस्माकम् ऊर्जां प्राप्नुमः।